अत एकादशोऽध्यायः सूत उवाच आनर्तान् सौपव्रज्य स्वृद्धान् जनपदान् स्वकान् दद्मौ दरवरं तेषां विषादं शमयन्निव स उच्चकाशे धवलोदरोदरोऽपि उरुक्रमस्याधरशोणशोणिमा दाद्मायमानः करकञ्जसम्पुटे यताब्जषण्डे कलहंसौत्स्वनः तमुपश्रुत्य निनदं जगद्भयभयावहं प्रत्युद्ययुः प्रजाः सर्वाः भर्तृदर्शनलालसाः तत्रोपनीतबलयोरवेर्दीपमिवादृताः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रोचुः हर्षगद्गदया गिर पितरं सर्वसुहृदम् अवितारमिवार्पकाः नतास्मते नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परः प्रभुः भवायनस्त्वं भव विश्वभावन त्वमेव माता तसुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाता भवता स्म यद्वयं त्रैविष्टपानामपि दूरदर्शनं प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं यर्ह्यम्बुजाक्षापससारभो भवान् कुरून्मधुं वात सुहृद्दिदृक्षया तत्राब्धकोटिप्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीं मधुभोजदशार्हार्ह कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वत्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैः वृतपद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैः अन्तःप्रतिहतातपां सम्मार्जितमहामार्गरत्यापणकचत्वरां सिक्तां गन्धजलैरुक्तां फलपुष्पाक्षताङ्कुरैः द्वारिद्वारि गृहाणां च दद्यक्षतफलेक्षुभिः अलङ्कृतां पूर्णकुम्भैः बलिभिर्धूपदीपकैः निशम्य प्रेष्टमायान्तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्भोजाम्बवतीसुतः प्रहर्षवेगोच्छशितशयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः स सुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्जग्मूरतैर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भातकपोलवदनश्रियः नटनर्तकगन्धर्वाः सूतमागतवन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमाददे प्रह्वाभिवादनाश्लेषकरस्पर्शस्मितेक्षणैः आश्वास्य चाश्वपाकेभ्यो वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैस्तविरैरपि आशीर्भिर्युज्यमानोऽन्यैः वन्दिभिश्चाविशत्पुरं राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः हर्ण्याण्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हि दृशः श्रियो धामाङ्गमच्युतं श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजं सितातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पति पिशङ्गवासावनमालया बभू घनो यतार्कोडुपचापवैद्युतैः
प्रविष्टस्तु गृहं पित्रोः परिष्वक्तस्व मातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहस्नुतपयोदराः हर्षविह्वलितात्मानः शिशिचुर्नेत्रजैर्जलैः अताविशत्स्वभवनं सर्वकाममनुत्तमं प्रासादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनो महोत्सवाः उत्तस्तुरारात् सहसा सनाशयात् साकं व्रतैर्व्रीडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरेपतिं निरुक्तमप्यास्रवदम्बुनेत्रयोः विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्ग्रियुगं नवं नवं पदे पदे काविरमेत तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हिचित् एवं नृपाणां कृतिभारजन्मनाम् अक्षौहिणीभिः परिवृत्ततेजसां विदाय वैरं शसनो यथानलं मिथो वदेनो परतो निरायुधः स एष नरलोकेऽस्मिन् अवतीर्णस्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावपिशुनामलवल्गुहास व्रीडावलोकनिहतो मदनोऽपि आसां सम्मुह्य चापमजहात्प्रमदोत्तमास्ताः यस्येन्द्रियं विमतितुं कुहकैर्न शेकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्तैः यथा बुद्धिस्तदाश्रया तं मे निरे अबला मूढाः स्त्रैणं चानुव्रतं रहः अप्रमाणविदो भर्तुः ईश्वरं मतयो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्दे नैमिषीयोपाख्याने श्रीकृष्णद्वारका प्रवेशो नाम एकादशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिकाजीवनस्मरणं गोविन्दा गोविन्दा प्रेमिकेन्द्र सद्गुरु महाराज की जय।